श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं 43 सर्गः। देवदेवे गते तस्मिन् सोऽङ्गुष्ठाग्रनिपीडितां कृत्वा वसुमतीं राम वत्सरं समुपासत। अथ संवत्सरे पूर्णे सर्वलोकनमस्कृतः उमापतिः पशुपतिः राजानम् इदमब्रवीत्। प्रीतस्तेऽहं नरश्रेष्ठ करिष्यामि तव प्रियं शिरसा धारयिष्यामि शैलराजसुतामहं। ततो हैमवती ज्येष्ठा सर्वलोकनमस्कृता तदा साति महद्रूपं कृत्वा वेगं च दुस्सहम्। आकाशादपतद्राम शिवे शिवशिरस्युत अचिन्तयच्च सा देवी गंगा परमदुर्धरा। विशाम्यहं हि पातालं स्रोतसा गृह्य शङ्करम्। तस्यावलेपनं ज्ञात्वा क्रुद्धस्तु भगवान् हरः। तिरोभावयितुं बुद्धिं चक्रे त्रिनयनस्तदा सा तस्मिन् पतिता पुण्या पुण्ये रुद्रस्य मूर्धनि। हिमवत् प्रतिमे राम जटामण्डलगह्वरे सा कथं चिन्महीं गन्तुं नाशक्नोद्यत्नमास्थिता। नैव सा निर्गमं लेभे जटामण्डलमन्ततः। तत्रैवा बभ्रमद्देवी संवत्सरगणान् बहून्। तामपश्यत् पुनस्तत्र तपः परममास्थितः। सतेन तोषितश्चासीत् अत्यन्तं रघुनन्दन। विससर्ज ततो गंगां हरो बिन्दुसरः प्रति। तस्यां विसृज्यमानायां सप्तस्रोतांसि जग्गिरे। ह्लादिनी पावनी चैव नलिनी च तथैव च। तिस्रः प्राचीन दिशं जगमुः गंगाः शिवजलाः शुभाः। सुचक्षुश्चैव सीता च सिन्धुश्चैव महानदी। तिस्रश्चैतादिशं जगमुः प्रतीचीन्तु दिशं शुभाः। सप्तमी चान्वगात्तासां भगीरथ रथं तदा। भगीरथोऽपि राजर्षिः दिव्यं स्यन्दनमास्थितः। प्रायादग्रे महातेजा गंगा तं चाप्यनुव्रजत्। गगनाच्छङ्करशिरः ततो धरणिमागता। असर्पत जलं तत्र तीव्रशब्दपुरस्कृतं। मत्स्यकच्छपसङ्घैश्च शिंशुमारगणैस्तथा। पतद्भिः पतितैश्चैव व्यरोचत वसुन्धरा। ततो देवर्षि गन्धर्वा यक्षसिद्धगणास्तथा व्यलोकयन्त ते तत्र गगनाद्गां गतां तदा। विमानैर्नगराकारैर्हयैर्गजवरैस्तदा। पारिप्लवगताशापि देवतास्तत्र विष्ठिताः।
तदद्भुतम् इमं लोके गङ्गावतरमुत्तमम् दिदृक्षवो देवगणाः समेयुरमितौजसः सम्पतद्भिः सुरगणैः तेषां चाभरणौजसा शतादित्यम् इवा भाति गगनं गततो यदम् शिंशुमारोरगगणैः मीनैरपि च चञ्चलैः विद्युद्भिरिव विक्षिप्तैः आकाशम् अभवत्तदा पाण्डुरैः सलिलोत्पीडैः कीर्यमाणैः सहस्रधा शारदाभ्रैरिवाकीर्णं गगनं हंस सम्प्लवैः क्वचिद्रुततरं याति कुटिलं क्वचिदायतं विनतं क्वचिदुद्भूतं क्वचिद् याति शनैः शनैः सलिलेनैव सलिलं क्वचिदभ्याहतं पुनः मुहुरोर्ध्वपथं गत्वा पपात वसुधां पुनः तच्छङ्करशिरो भ्रष्टं भूमितले पुनः व्यरोचत तदा तोयं निर्मलं गतकल्मषम् तत्रर्षिगण गन्धर्वा वसुधातलवासिनः भावाङ्गपतितं तोयं पवित्रमिति पस्पृशुः शापात् प्रपतिता ये च गगनात् वसुधातलं कृत्वा तत्राभिषेकं ते बभूवुर्गतकल्मषाः धूतपापाः पुनस्तेन तोयेनाथ शुभान्विताः पुनराकाशमावेश्य स्वाल्लोकान् प्रतिपेदिरे मुमुदे मुदितो लोकः तेन तोयेन भास्वता कृताभिषेको गङ्गायां बभूव गतकल्मषः भगीरथो हि राजर्षिः दिव्यं स्यन्दनमास्थितः प्रायादग्रे महाराजः तं गङ्गापृष्ठतोऽन्वगात् देवाः सर्षिगणाः सर्वे दैत्यदानवराक्षसाः गन्धर्वयक्षप्रवराः सकिन्नरमहोरगाः सर्पाश्चाप्सरसो राम भगीरथरथानुगाः गङ्गामन्वगमन् प्रीताः सर्वे जलचराश्रये यतो भगीरथो राजा ततो गङ्गा यशस्विनी जगाम सरितां श्रेष्ठा सर्वपापप्रणाशिनी ततो हि यजमानस्य जहनोरद्भुतकर्मणः गङ्गा सम्प्लावयामास यज्ञवाटं महात्मनः तस्यावलेपनं ज्ञात्वा क्रुद्धो जहनुश्च राघव अपिबत्तु जलं सर्वं गङ्गायाः परमाद्भुतम् ततो देवाः सगन्धर्वा ऋषयश्च सुविस्मिताः पूजयन्ति महात्मानं जहनुं पुरुषसत्तमम् गङ्गां चापि नयन्ति स्म दुहितृत्वे महात्मनः ततस्तुष्टो महातेजा श्रोत्राभ्याम् असृजत् प्रभुः तस्माज्जह्नुसुता गङ्गा प्रोच्यते जाह्नवीति च जगाम च पुनर्गङ्गा भगीरथरथानुगा सागरं चापि सम्प्राप्ता सा सरित् प्रवरा तदा
रसातलमुपागच्छत् सिद्ध्यर्थं तस्य कर्मणः भगीरथोऽपि राजर्षिः गङ्गामादाय यत्नतः पितामहान् भस्मकृतान् अपश्यत् गतचेतनः अथ तद्भस्मनां राशिं गङ्गासलिलमुत्तमम् प्लावयत् पूतपाप्मानः स्वर्गं प्राप्ता रघुत्तम। त्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 43 सर्गः।